तदेकम्बलनिषित्य येन श्रेयोऽहमाप्नुयां। श्रीभगवान् उवाच, लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया न का, ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां। न कर्मणा मनारम्भात् नैष्कर्म्यं पुरुषो श्नुते, न चासंन्यासनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातुतिष्ठत्य कर्म कृत् कार्यते ह्यवसः कर्मा सर्वः कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियद्वान् विमूढात्मा मिथ्याचारः स उच्यते। कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियद्वान् विमूढात्मा मिथ्याचारः स उच्यते। यस्येन्द्रियाणि मनसा नियम्य रभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्ता स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो च कर्मणः शरीरयात्रा अपि चाते।